नूतन जलधर रुचये गोपवधूरीरुकूलजोराय तस्मै कृष्णाय नमः संसारमहेरुहस्य बीजाय कारिकावल्यां साधर्म्य वैधर्म्य प्रकरणं तत्र द्रव्यादयः पञ्चभावा अनेके समवायिनः इति अस्य पादस्य अर्थानुसन्धानं कृतम्। अग्रे सत्तावन्तस्त्रयस्त्वाद्या गुणादिर्निर्गुणक्रियः इति त्रयः आद्याः सत्तावन्तः सत्तावत्वं त्रयाणाम् आद्यानां समानो धर्मः साधर्म्यं त्रयाणाम् आद्यानाम् इति चेत् आदयः त्रयः के द्रव्यं गुणः कर्म एतेषां सत्तावत्वं साधर्म्यं। सत्ता नाम का सा जातिः या जातिः परा जातिः जातिः सामान्यं केषु वर्तते द्रव्ये गुणे कर्मणि च वर्तते। उत्क्षेपणत्वं जातिः रूपत्वं जातिः नैल्यं जातिः एवं पटत्वं जातिः पुस्तकत्वं जातिः पृथिवीत्वं जातिः है ना। पृथिवीत्वं जातिः इति चेत् द्रव्यगतजातिः खलु सा। एवं एतेषु त्रिषु एव जातिः त्रिष्वपि व्याप्य विद्यमाना जातिः सत्ता जातिः। अतः सत्ता जातिः परा जातिः इत्येवं रूपेण पूर्वं प्रोक्तमासीत्। एते त्रयः आद्याः द्रव्यगुणकर्माणि सत्तावन्तः सत्तावत्वं द्रव्यगुणकर्मणां समानो धर्मः। पूर्वम् अनेकत्वे सति भावत्वे सति समवायित्वं सप्तानां साधर्म्यमित्युक्तम्। न द्रव्यादि पञ्चानां साधर्म्यम् इत्युक्तं। क्षम्यतां पञ्चानां साधर्म्यमित्युक्तं। सप्तानां तु प्रमेयत्वम् अभिधेयत्वम् एवं पदार्थत्वम् एवं अन्यत् किं साधर्म्यं ज्ञेयत्वं। सप्तानामपि साधर्म्यं ज्ञेयत्वादिकमुच्यते इत्युक्तमासीत्। सप्तानां ज्ञेयत्वादिकं साधर्म्यं पञ्चानां भावत्वे सति अनेकत्वे सति समवायित्वं साधर्म्यम्। एवं एतेषां त्रयाणां द्रव्यगुणकर्मणां समवायकर्मणां सत्तावत्वं साधर्म्यम्। गुणादीनां साधर्म्यं वदति द्रव्यं विहाय। गुणादिर्निर्गुणक्रियः गुणादीनां निर्गुणत्वं साधर्म्यं गुणादीनां निष्क्रियत्वं साधर्म्यं। गुणः कर्म कुत्र वर्तते द्रव्ये एव वर्तते। गुणः गुणे नास्ति गुणः कर्मादिषु नास्ति। कर्म कुत्र अस्ति द्रव्ये एव वर्तते। न गुणे न कर्मणि नापि सामान्ये कुत्रापि नास्ति वर्तते तत्रैव। अतः गुणादीनां समानो धर्मः कः इति चेत् निर्गुणत्वं निष्क्रियत्वं गुणरहितत्वं गुणादीनां समानो धर्मः। क्रियारहितत्वं गुणादीनां समानो धर्मः। तदेव उक्तवत्र गुणादिर्निर्गुणक्रियः। समझ में आया? ये षट पदार्थ का साधर्म्य है द्रव्य विहीन द्रव्य रहित अन्येषां द्रव्य भिन्न षट पदार्थानां साधर्म्यम् एवं वक्तुं शक्यते। अग्रे सामान्यपरिहीनास्तु सर्वे जात्यादयो मताः।
सामान्यं नाम जातिः जातिः कुत्र अस्ति द्रव्ये गुणे कर्मणि च वर्तते है ना हाँ तर्हि तद्भिन्नाः पदार्थाः के समवायः सामान्यं विशेषः समवायः अभावः सामान्यं विशेषः समवायः अभावः साथ में 3 गया तो 4 ही ना तो सामान्यादीनां साधर्म्यं किं सामान्यपरिहीनत्वं साधर्म्यं सामान्यपरिहीनत्वं नाम सामान्यहीनत्वं जातिरहितत्वं समानो धर्मः केषां सामान्यादीनां चतुर्णां सामान्यादिचतुर्णां समानो धर्मः जातिरहितत्वं सर्वे जात्यादयः सामान्यपरिहीनाः मताः द्रव्यादिषट्पदानां सप्तपदार्थानां साधर्म्यं ज्ञेयत्वादिकम् द्रव्यादि षड् पदार्थानां साधर्म्यं भावत्वे सति अनेकत्वे सति समवायित्वम् एवं द्रव्यादीनां त्रयाणां साधर्म्यं सत्तावत्वम् गुणादीनां साधर्म्यं निर्गुणत्वं निष्क्रियत्वं है ना गुणादि षड् भावानां षट् पदार्थानां भावानाम् इति न अभावोऽपि आयाति खलु अतः एवं जात्यादीनां सामान्यादीनां साधर्म्यं सामान्यपरिहीनत्वं सामान्यरहितत्वं जातिरहितत्वं चतुर्णां साधर्म्यम् इत्यर्थः अग्रे पुनः पारिमाण्डल्यभिन्नानां कारणत्वमुदाहृतम् कारणत्वं साधर्म्यं केषां सर्वेषामेव कारणत्वम् अस्ति परन्तु एकस्य नास्ति कस्य इति चेत् पारिमाण्डल्यस्य किं नाम पारिमाण्डल्यं पारिमाण्डल्यं नाम किम् परिमण्डलस्य इदं पारिमाण्डल्यं परिमण्डलं परमाणुः परिमण्डलं नाम परमाणुः परिमण्डलस्य परमाणोः इदं किं परिमाणं परमाणोः परिमाणं पारिमाण्डल्यम् कार्यं भवति चेत् कारणेन विना न कारणमस्ति चेदेव कार्यं भवति जगतीतले विद्यमानं सर्वमपि यस्य कस्यापि कार्यस्य कृते कारणमेव भवति भवानपि एकस्य कार्यस्य कृते कारणम् अहमपि एकस्य कार्यस्य कृते कारणं पुस्तकमपि एकस्य कार्यस्य कृते कारणम् उपनेत्रमपि कारणं पुस्तकं किं पुस्तकस्य पत्राण्यपि कारणानि पुस्तकस्य कृते पुस्तकपत्रे विद्यमानम् एकैकम् अवयवरूपेण विद्यमानं परमाणुः अणुः अस्ति खलु तदपि कारणं कथम् इति चेत् अणुद्वयमस्ति चेदेव द्व्यणुकम् उत्पद्यते द्व्यणुकत्रयमस्ति चेदेव त्र्यणुकम् उत्पद्यते त्र्यणुकचतुष्टयमस्ति चेदेव चतुरणुकम् उत्पद्यते ये तो सामान्य है रूपमपि कारणं रसः अपि कारणं सब कारण है परंतु एक ही एक कारण नहीं हो सकता वो है पारिमाण्डल्य नाम परमाणु परिमाणु परमाणु कारण होता है परमाणु में रहने वाला परिमाण परिमाण किं गुणः परिमाणं गुणः रूप रस गंध स्पर्श संख्या परिमाण इत्यस्ति खलु परमाणोः यत् परिमाणं वर्तते अणुः तत्र यत् परिमाणं वर्तते तत् कस्यापि कारणं न भवति
तद्भिन्नं समस्तं कारणं भवति। तद्भिन्नस्य सर्वस्थापि परमाणुपरिमाणभिन्नस्य सर्वस्यापि कारणत्वं साधुर्यम्। वो भी देखिए, गुण में परिमाण जो है वो भी परमाणु का परिमाण, द्विअणु का परिमाण अधिकं कारणमेव, परमाणुगत परिमाणमेकं कारणं न भवति, कस्यापि कारणं न भवति। जो कैसे है वो युक्ति बोलते हैं, वही समझने का है। क्योंकि ये है, इसमें एक परिमाण तो है, दो चश्मा मिलेंगे तो उसका तो परिमाण अलग हो जाएगा, वेट ज़्यादा होता है ना। पत्रद्वयं यदि संयोज्यते तर्हि यत् पत्रं जायते तत्पत्रस्य परिमाणम् अधिकं भवति, दीर्घं भवति, यथा कथमपि वेट अपि अधिकं भवति, विस्तारः अपि अधिको भवति परिमाणं। परन्तु परमाणुपरिमाणं तेन किमपि न जायते। द्विअणुकपरिमाणेन परमाणुपरिमाणेन द्विअणुकं जायते, द्विअणुकेन त्र्यणुकं जायते, द्विअणुकगतपरिमाणेन त्र्यणुके परिमाणवृद्धिः भवति। परन्तु परमाणुगतपरिमाणं कस्यापि कारणं न भवति। क्यों? जैसे अभी महत् होगा तो उससे बड़े ही उत्पन्न होगा, उत्कृष्ट। एतत् 5 किलो अस्ति चेत् अनेन सह एकं योज्यते चेत् अनेन उपजायमानं किं भवति? 10 किलो भवति अथवा 8 किलो भवति, नाम उत्कृष्टपरिमाणमेव जायते। वस्तु अपि भिन्नम् उत्पन्नं, वस्तुनि विद्यमानपरिमाणमपि अधिकम् अभूत्, है ना? तो यत्किमपि परिमाणम् अन्येन परिमाणेन सह मिश्रणं जातं चेत् तदानीम् उत्कृष्टपरिमाणमेव जनयति। वो है नियम। अभी अणु परिमाण होगा ना, अणु में एक परिमाण है, अणु का उत्कृष्ट परिमाण क्या होगा? हम समझते हैं द्विअणु परिमाण, परंतु अणु का परिमाण द्विअणु का परिमाण उत्कृष्ट नहीं है, वो अपकृष्ट है। अणु माने सूक्ष्म, सूक्ष्म का उत्कृष्ट परिमाण क्या होता है? अति सूक्ष्म ही होगा ना। समझ में आया? परिमाणस्य स्वापेक्षया उत्कृष्ट परिमाणजनकत्वं नियमः। यथा द्विअणुकपरिमाणेन त्र्यणुकपरिमाणं जायते, यदि परमाणुपरिमाणम् इति भवति तत् परमाणुपरिमाणम् अतिसूक्ष्मं तस्यापि उत्कृष्टपरिमाणम् इति चेत् किं भवेत्? अणुतरं परिमाणं भवेत्। तादृशं नास्ति एव, क्योंकि अणुरेव अस्ति। अणोरनन्तरं परमाणोः अनन्तरम् अन्यत् किमपि लघुपरिमाणमेव नास्ति। अणोः महदणोः महत्तरत्ववत् अणोः अणुतरत्वम् इत्येवं रूपेण नियमस्य सत्त्वात् परमाणुपरिमाणापेक्षयापि उत्कृष्टं ततोपि सूक्ष्मं परिमाणं न भवितुमेव अर्हति। है ही नहीं ना, अणु ही लास्ट है, अणोरनन्तरं किमपि नास्ति। परमाणोः अनन्तरं किमपि अस्ति चेत् तदेव परमाणुः। समझ में आया? यस्य पुनः अवयवविश्लेषः एव न भवितुमर्हति
सएव खलु परमाणु। फिर जिसका विभजन ही नहीं हो सकता है वो परमाणु है। उस परमाणु से उत्पन्न होने वाला जड़ को हो सकता है, परंतु उस परमाणु का परिमाण से उत्पन्न होने वाला क्या होना चाहिए? उत्कृष्ट परिमाण होना चाहिए। अणोः उत्कृष्ट परिमाणम अणुतरमेव भवति, तत्तु नास्त्येव। अतः अणुः द्व्यणुकस्य कारणं भवितुमर्हति, परन्तु अणुपरिमाणं कस्यापि कारणं न। समझ में आया? गुरुजी, जैसे अणु का उत्कृष्ट, अणु परिमाण का उत्कृष्ट अणुतरम भवति, तेनैव प्रकारेण त्रिद्वेणुक संयोगेन द्वेणुक परिमाणस्य उत्कृष्ट स्थितिः। त्रिद्वेणुक परिमाणेन उत्कृष्टं तु त्रिणुक परिमाणं भवति। त्र्यणुकस्य उत्कृष्टं तु चतुरणुकं, द्व्यणुकस्य उत्कृष्टं तु त्र्यणुकं। यदि अणुः अस्ति तस्यापि उत्कृष्टं द्व्यणुकं, परन्तु अणुपरिमाणस्य उत्कृष्टमिति चेत् अणुतरपरिमाणम् इति वक्तव्यम्। अणुतरं किमपि नास्ति एव। अतः अणुपरिमाणेन कस्यापि जनिः न भवति। अतः अणुपरिमाणस्य कारणत्वं नास्ति। अणोः कारणत्वमस्ति, तत् जानन्तु भवन्तः। अणोः कारणत्वमस्ति, परन्तु अणुपरिमाणस्य कारणत्वं नास्ति। अतः अणुपरिमाणभिन्नानां कारणत्वं साधर्म्यम्। केवलम् अणोः परिमाणं पृथिवीपरमाणुः भवेत्, जलपरमाणुः भवेत्, अथवा वायुपरमाणुर्वा तेजःपरमाणुर्वा भवेत्, तस्य परमाणोः यत् परिमाणं वर्तते तदेव केवलं कारणं न भवति, अन्यत् सर्वं कारणं भवति इत्यर्थः। अतः परमाणुपरिमाणभिन्नानां कारणत्वं साधर्म्यं, पारिमाण्डल्यभिन्नानां परमाणुपरिमाणभिन्नानां भिन्नानाम् अन्येषाम् इत्यर्थः कारणत्वं साधर्म्यम्। पारिमाण्डल्यभिन्नानां कारणत्वम् उदाहृतं, कारणत्वं साधर्म्यं समानो धर्मः इति उदाहृतं प्रोक्तम् इत्यर्थः। समझ में आया आपको? ओके। इदानीं कारणत्वम् इत्युक्तं खलु, तर्हि किं नाम कारणत्वं? कारण माने क्या है? बीच में प्रश्न आ गया। कारणत्वं साधर्म्यं, तदपि परमाणुपरिमाणभिन्नानामेव कारणत्वम् इत्युक्तं। तर्हि जगत् सर्वं कारणं भवति यस्य कस्यापि, तर्हि कतिविधं कारणं वर्तते, किं किं कारणं, कारणस्य स्वरूपं किम् इति मध्ये एकः सन्देहः उत्पन्नः। उत्पन्नस्य सन्देहस्य परिहारः कार्यः एव। अनन्तरमेव अग्रे पुनः साधर्म्यं वा वैधर्म्यं वा अस्ति चेत् वक्तव्यम्। अतः इदानीं मध्ये अन्यथा सिद्धिशून्यस्य इत्यारभ्य कारणत्वस्य लक्षणं वदति, कतिविधं कारणं वर्तते इति विस्तारयति। वो जानते ही आप भी, त्रिविधम् इत्यादि रूपेण। तत् किम् अत्र उपपादयति इति अग्रिमे वर्गे आलोकयामः। समझ में आया ना? अभी बोला।